Now, a Vedic mantra will be chanted by our Arun sir. Later, we will move on to our lamp lighting ceremony. श्रीगुरुभ्यो नमः। ॐ सहनावतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। हरि ओम। संनो मित्र संवरुण संनो भवत्तर्जमा संनो इंद्र बृहस्पति संनो विष्णुरुक्रम। नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म बुद्धिस्वामी रीतं बुद्धिस्वामी सत्यं बुद्धिस्वामी तन्मामवतु तद्वक्तारम् अवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्ति। हरि ओम। ओम भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्चिमाक्षरभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवागं स्वस्तनुभिर्व्यसेमदेवहितं ददायुः। स्वस्ति न इंद्र वृद्धस्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। हरि ओम। मधुवातारितायते मधुक्षरन्ति सिन्धवः मार्दिन सन्तोषुधि मधुनक्तमुतशोषि मधुमत्पार्थिवं रजा मधुदूरस्तु न पीता मधुमन्न वनस्पति मधुमङ्गस्तु सूर्य माध्यगावो भवन्तु न। ॐ शान्ति शान्ति शान्ति। हरि ओम। आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथ बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं मां ब्रह्म निराकुर्जं मामा ब्रह्म निराकरदो निराकरणमस्तु अनिराकरणं मे अस्तु तदात्मनि निरतेज उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्ति। हरि ओम। जस्छन्दसा मृषभविश्वरूप छन्दोबद्धमृतत्संबभूव समेन्द्रमेधया स्पृणोतु अमृतस्य देवधारण भूयासं शरीरं मे विचर्षणं जीव मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणो कुशोषि मेधापीत श्रुतं मे गोपाय आवहन्ति वितन्नना कुर्वन्ना चिरमात्मन वासांसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमसां कुशभिस्सा आमायन्तु ब्रह्मचारिणः सह भीमायन्तु ब्रह्मचारिणः सह प्रमायन्तु ब्रह्मचारिणः सह दमायन्तु ब्रह्मचारिणः सह
समयन्तु ब्रह्मचारिणः सह जोषो जनवसानि सह श्रेयान् वसस्वदानि सह तन्ता भग प्रविशानि सह समागव प्रविशनि सह तुस्मिन् सहस्रशाखे निवगाहं तैमिलिजे सह यथा प्रतायन्ति यथा मासाम् अर्जरम् एवं मां ब्रह्मचारिण धातरयन्तु सर्वतः सह पृथिवीशोषि प्रमपाहि प्रमबद्धस्य ॐ शान्ति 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 हरि ओं वेदमनुचाचार्यन्ते वासेन मनुशास्ति सत्यं वद धर्मं चर साध्यान्मा प्रमद आचार्याय प्रियं धनमाहृत प्रजातन्तुं मा व्यवत्सेत्सि सत्तान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूतैन प्रमदितव्यं श्रद्धाय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं पितृदेवो भव आचार्य देवो भव अतिथि देवो भव जन्मनवद्धानि कर्माणि तानि सेवितव्यानि न इतराणि जन्मास्माकं सुचरितानि तानि तपस्यानि न इतराणि जे के चस्मच्छ्रेंस ब्रह्मणा तेषां तया सनेन प्रशंसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं ह्रिया देयं भिया देयं संविदा देयम् एषो आदेशो एषो उपदेशो एषा वेदोपनिषत् एतदनुशासनम् एवम् उपासितव्यम् एवमुचितदुपस्यम् ॐ शान्ति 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 हरि ओं संगच्छुद्धं संवदद्धं संभूमनांसि जानतां देवाभागं यथा पूर्वे संजानना उपासते समानमन्त्रसमिति समानि समानं मनसः चित्तमेषां समानं मन्त्रभिमन्त्रये सब समानेन वो हविषाजुहोमि समानिव आकुति समाना हृदयानिव समानमस्तु वो मन यथा वसुशासति ॐ शान्ति शान्ति शान्तिः हरि ओं पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरि ओं तत्सत् श्री श्रीरामकृष्णाय अर्पणमस्तु अयम् आरम्भो शुभाय भवतु। Now, I would request all the dignitaries who are present here, please come forward and offer light to the lamp, starting with Mr. Arun Kumar Giri. Next, I would request everyone, সবাইকে অনুরোধ করব স্যার মঞ্চের সামনে চলে আসুন প্রদীপ প্রজ্বলন করার জন্য।